प्रिय भक्तों, गोपाल सहस्त्रनाम स्तोत्र लीलाधारी भगवान श्री कृष्ण के 1008 नामों का ऐसा दिव्य संग्रह है जिसके श्रवण या स्मरण मात्र से ही मनुष्य के किए समस्त पापों का नाश हो जाता है। यह स्तोत्र भक्तों का कल्याण करने वाला तथा महारोगों का निवारण करने वाला है। जो भक्त महान दरिद्रता से युक्त हैं, उन्हें विष्णु भक्ति से संपन्न होकर कार्तिक महीने में रात्रि काल में इसका क्रम से 108 बार पाठ करना चाहिए। जो भक्त तुलसी माला धारण करके भक्ति पूर्वक रविवार, शुक्रवार, द्वादशी तिथि अथवा श्राद्ध के दिन विधि विधान के साथ गोपाल सहस्त्र नाम का नित्य पाठ करना प्रारंभ करते हैं, वह विष्णु लोक को प्राप्त होते हैं। तथा जो व्यक्ति सुगंधित द्रव्यों का तेल लगाकर एकादशी के दिन स्नान करके ब्राह्मणों को भोजन तथा दक्षिणा देने के बाद गोपाल सहस्त्र नाम का पाठ करना प्रारंभ करते हैं, वह जीवन में सब कुछ प्राप्त कर लेते हैं। प्रत्येक व्यक्ति को इस स्तोत्र का 108 बार या 1008 बार पाठ या श्रवण अवश्य ही करना चाहिए। तो चलिए हम इस दिव्य गोपाल सहस्त्र नाम स्तोत्र का पाठ श्रवण करते हैं। ओम अथ श्री गोपाल सहस्त्रनाम स्तोत्रम्। अस्य श्री गोपाल सहस्त्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः। श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः किलकम्। श्री कृष्ण चंद्र भक्ति रूप फल प्राप्तये श्री गोपाल सहस्त्रनाम जपे विनियोगः। ध्यान। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्यांगभूषं भजे। स्तोत्रम्। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महिपालः सर्ववेदाङ्गपारगः धरणीपाललोको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगजीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहू भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरिप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकस्वभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्कहरितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दं मर्दनः सहस्राक्ष पुरीभेत्ता
महामारी विनाशनः शिवः शिवः तमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मिनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो रामश्च अञ्जलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा सज्जात संप्रीति राधा काम फलप्रदः वृन्दापतिः कौसनिधिः कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिः चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेलिहल्धर प्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिविधाता वरुणो वारुणो वरुणी प्रियः रोहिणी हृदयानन्दी वासुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नावाम्भो विरुदो वीरः वरदो वली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रीगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावासतत्त्वज्ञो हुतासन वरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभु विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामभद्वाह्वयी समी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदि भगवान् कंसमृत्युर्महात्मखी अश्वमेघो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्य चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाक्षितः प्रदः कमलाकमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधोमरः माधवो मधुहा माध्वी
माध्वीको मधवो मधु मुञ्जाटवी गाहमानो धेनुकारीर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्वेषी भाण्डीवरनशङ्खः क्रीडावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वन्दना भजधूव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामकामारिभक्तोऽयं पुराणपुरुषः कवि नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दन्तवरो मनुः योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभं सुरज्येष्ठो ब्रह्मा रुद्रहिभूषितः गणानां त्राणकर्ता च गणेशो ग्रहिणो ग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधो दामो गोपीरक्षणतत्परः पञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवधरारकः रुक्मिणीप्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामको भ्रामको हरिः सकलः शाश्वतो वीरो यदुवंशी शिवात्मकः पद्युमो बालकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाग्यो जालंधर विनाशनः सुरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च वाण्डवो बलवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनासनः रवरावो रवो रावो बालो बलबलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वरुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफलालयः कामः श्यामः सुखः श्रिदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपालचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरीगुरुनाश्रयः
साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीयो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः शैमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यसुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणीभर्ता साम्बकुष्ठविनाशनः रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः सहस्रशं शिवं भद्रं भावुकं भाविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारक रणक्षमः कृष्णः कमलपत्राक्ष कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी साखी वटः पिप्पलकः स्कृति म्लेच्छः हालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णु हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानु वीरबाहुर्महोदधिः समुद्रोब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो द्योर्दिवो दिवसो दिव्यो भव्यो भवि भयापहः पार्वती भाग्यय सहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी याम विधायकः वंशुली पांशुः पाण्डुअर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षिश्चिन्तामणिः प्रभु मणिर्दीर्णमणिश्चैव केदारो वदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विदुधय चन्द्रो रवि शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो
माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः शङ्कर्षणः शम्भु भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमुतसन्निभः कलाक्षयः सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वासुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनः प्रभु पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुवक्रमः अनिरुद्धश्च चक्ररथः सारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरी वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी वकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारीनृकेसरी पीतामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो अप्रतर्क्य स्वप्नवर्धनः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहविनिग्रहः मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः हुल्लारवीन्द्रनयनः चाडुरान्ध्रनिषूदनः इन्दीवरदलश्यामो बहिर्बर्हावतंसकः मुरलीनीनदाह्लादो दिव्यमाल्याम्बराश्रयः सूकपोलयुगः शुभ्रू युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहु चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धः दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररज्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पुण्यचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधाम तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिवैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्द्रुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवतीप्रियः मित्रविन्दानाग्नजिति लक्ष्मणासमुपासितः सुधाकरकुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वेद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः
सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः सर्वगुणैश्वर्यसम्पन्नो पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसङ्घः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवैश्यो गुणातीतः सर्वैस्सर्वप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थश्चन्दनसारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावर्जो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेवनमस्कृतः शेषपर्यङ्कशयनो वैतनेयरथोजयी अव्याहतबलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमायासमन्वितः नादबिन्दुकलातीत चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहश्चायन्तसंस्थितः देहश्चान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डलीसमुपाश्रितः ब्रह्मणः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभु सहस्रशीर्षाणपुरुषः सहस्राक्षसहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः दुहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो वेदानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारः चोरजारशिखामणिः परं ज्योतिपराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धान तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघोगनिकृन्तनः अपारकरुणासिन्धु
भगवान् भक्त तत्परः। इत श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्त्रनाम स्तोत्रम संपूर्णम्।